नारायणा किलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द अगोविन्द अथ श्रीमन्नारायणीये एकपञ्चाशदशकः अगासुरवदवर्णनं कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिप्रगेतरां समावृतो बहुतरवत्समण्डलैः सते मन निरगमीश जे मन कदाचन व्रज समं भवान वनाशने विहितमति विप्रगेतरा सवृ बहुत सल सन जे मन विजतस्तव चरण भुज वयाद उदंचित त्रिभुवन पवनम्रजा महर्षयपुलधर महर्षय बर उदू उदूहिरे क्षणोत्सवा प्रचारयत्य विरश यरलशाजे तले पशुन विभो भवति समं कुमार अगासुरा यरुधध वर्तनी भयानक सप दिशन काकती महाचल प्रतिमतोर्गु गुहा प्रसारित प्रतिमुक मुखोदर विहरण कौतुकागता गता, गता कुमारका किमपि विधूर गेय प्रमादत प्रविशति पन्नघोधरं क्व तनो पशुपकुले सवात्सके विधन्निधं त्वमपि विवेशितप्रभो सुहृज्जनं विशरणमाशु रक्षितुं गलोधरे विपुलितवर्ष्मणा महोरगे लुटति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डलो विमोचयन् पशुपपशून् पशून् विनिर्ययौ क्षणं दिवि त्वदुपग मार्तमास्थितं महासुरप्रभवमहो महो, महो महत् विनिर्गते त्वयितु नीलीन मञ्जसा न भस्तले ननृतुरतो जगुस्सुराः सविस्मयै कमलभवादिभिस्सुरैः अनुधृतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवानतनुत भोजनोत्सवं विशानिकामपि मुरलीं नितम्बके निवेशयन् कबलधरक्कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजित सुकाशनं त्विह तव गोपमण्डले मकाशनात्प्रियमिव देवमण्डले इति स्तु तस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलयगदात् प्रपाहि मां सुकाशनं त्विह तव गोपमण्डले मकाशनात् प्रियमिव देवमण्डले इति स्तु तस्त्रिदश वरैर्जगत्पते प्रपाहि माम् यदि श्रीमन्नारायणीये एकपञ्चाशदशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसंकीर्तनं गोविन्द गोविन्दा